अभिवादे अहमस्मि नारायण दत्तमिश्रः अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। साम्प्रतं प्रस्तूयन्ते वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य नवदिल्लीस्थे भारतीय कृषि अनुसन्धान संस्थाने ग्लोबल मिलेट्स अर्थात् श्रीयन्न इत्येतदाधृत्य आयोज्यमानस्य सम्मेलनस्य उद्घाटनं करिष्यति। प्रधानमन्त्री एतस्मिन् अवसरे सम्मेलनमेतत् सम्बोधयिष्यति अपि। द्विदिनात्मके वैश्विक सम्मेलने उत्पादकानाम् उपभोक्तॄणाम् अन्येषां हितधारकाणां च मध्ये पोषकान्नानां जागरूकता परप्रचारम् आश्रित्य एतादृशानाम् अन्नानां मूल्यशृङ्खलायाः विकासमाधृत्य पोषकान्नानां स्वास्थ्यहट्टकसम्बद्धताम् अनुसृत्य अथ समग्रतः एतेषां हि पोषकान्नानाम् अनुसन्धानात्मकविकासक्रमम् आलक्ष्य चर्चासत्राणि अत्र आयोजितानि भविष्यन्ति, यत्र विभिन्नदेशेभ्यः आगताः कृषिमन्त्रिणः, अन्ताराष्ट्रीयाः वैज्ञानिकाः, पोषणविशेषज्ञाः, स्वास्थ्यविशेषज्ञाः, उद्योगजगतः दिग्गजाः, अन्ये च हितधारकाः भागं ग्रहीष्यन्ति। प्रधानमन्त्री नरेन्द्र मोदी बांग्लादेशस्य प्रधानमन्त्रिपदे समासीना च शेख हसीना अद्य भारत बांग्लादेश मैत्री वातीन्धननालिका रेखायाः उद्घाटनं दृश्यश्रव्यतन्त्रीय समुपवेशनक्रमेण करिष्यतः। एषा भारत बांग्लादेश मैत्री वातीन्धननालिका रेखा 77,300 कोटि रूप्यकाणां व्ययेन निर्मिता अस्ति। एतस्याः वातीन्धननालिका रेखायाः बांग्लादेशस्य व्ययभागः प्रायः 85,200 कोटि रूप्यकात्मकः जातः, यह भारत प्रशासनेन अनुदान रूपेण साहाय्यत्वेन निर्व्यूढः अस्ति। तावदेतस्यां वातीन्धननालिका रेखायां प्रतिवर्षं 10 लाख मीट्रिक टन मितस्य उच्चगतिक डीजलेन्धनस्य परिवहनस्य क्षमता अस्ति। प्रारम्भे उत्तर बांग्लादेशस्य 7 जनपदेषु उच्चगतिक डीजलेन्धनस्य आपूर्तिः एतया वातीन्धननालिका रेखया करिष्यते। वस्तुतः भारत बांग्लादेश मैत्री वातीन्धननालिका रेखायाः परिचालनेन उच्चगतिक डीजलेन्धनस्य भारतात् बांग्लादेशं प्रति स्थानान्तरणं यद् भविष्यति तद्द्वारा स्थायी विश्वासप्रवर्धनं, पर्यावरणानुकूलतां प्रति देशद्वयस्य जागरूकता संवर्धनम् अथ च द्वयोः देशयोः ऊर्जा सुरक्षा क्षेत्रे सहकार्याधिक्यमपि सम्भवं स्यात्। भारतस्य G20 इत्यत्र अध्यक्षतायाः अन्तर्गतस्य नवसङ्घटितस्य स्टार्टअप 20 एङ्गेजमेण्ट् ग्रुप् इत्येतस्य समूहस्य द्वितीया मन्त्रणा अद्य प्रभृति सिक्किमस्य राजधान्यां गङ्गटोक् नगर्याम् आरभते। द्विदिनात्मके अत्र उपवेशने G20 इत्येतस्याः सदस्याः आमन्त्रितदेशानां प्रतिनिधयः, बहुपक्षीयसङ्घटनानां प्रतिनिधयः अथ भारतीय स्टार्टअप इकोसिस्टम् इत्येतस्याः प्रणाल्याः हितधारकाः आमन्त्रिताः सन्ति। सिक्किम सभा एषा जनवरी मासे हैदराबादे आयोजिते प्रथमे उपवेशनावधौ निर्धारितविषयं संवर्धयिष्यति। स्थापना मन्त्रणावधौ कार्यबलत्रयम् अर्थात् संस्थान संघटनोद्देश्य विकास प्रक्रियाः प्रतिनिधीनां परामर्शान् च समावेष्टुं वित्तसमावेशन स्थिरतायां परिष्कार विषये विचारः सञ्जातः। अत्रान्तरे संस्थानं संघटन कार्यबलं सर्वसम्मत्या निर्धारितेन निर्णयेन वैश्विक स्टार्टअप इकोसिस्टम् इत्येतस्याः प्रणाल्याः सामञ्जस्यम् उद्दिश्य कार्यं करिष्यति। इत्थम् एतत् स्टार्टअप्स् इति प्रणाल्याः कृते एकं वैश्विकं ज्ञानभण्डारं स्थापयिष्यति, यद्धि G20 देशानां मध्ये सर्वोत्तमकार्यप्रणालीनां प्रदर्शनं करिष्यति। भारतस्य अध्यक्षतायां शंघाई सहयोग संघटन पर्यटन प्रशासनस्य प्रमुखाणां मन्त्रणा गतदिने वाराणसीनगरे सम्पन्ना। उपवेशनस्य अध्यक्षतां पर्यटन संस्कृति मन्त्री जी किशन रेड्डी कृतवान्। अवधेयास्पदम् एतत् यत् शंघाई सहयोग संघटनस्य प्रथम पर्यटन सांस्कृतिक राजधानी रूपेण काशी घोषिता अस्ति। एषा मान्यता काशीनगरं वैश्विक पर्यटन मानचित्रे इतोपि अधिकं महत्त्वं प्रदास्यति। वाराणसी जो काशी सिटी है, शानदार कंट्रीज का कल्चरल सिटी के नाते घोषणा किया है। इसके कारण जो वाराणसी को, भारत को शानदार कंट्रीज से टूरिस्ट आने का एक अच्छे जो इसके संबंध में उपयोग होता है। आज भारत आने वाले दिन में एक टूरिज्म को बढ़ावा देने के लिए बहुत प्रयास करे। मेरा जो एक्सपेक्टेशन है आने वाले 2-3 साल के अंदर भारत टूरिज्म का बड़ा डेस्टिनेशन दुनिया में भारत उभर के आएंगे। केंद्रीय गृह सहकारिता मंत्री
अमित शाह अद्य गुजरातं गमिष्यति। दिनद्वयात्मके स्वीये यात्रावधौ गृहमन्त्री अद्य भारतीय दुग्धोत्पाद संघ पक्षतः गान्धीनगरे आयोज्यमाने 49तमे दुग्धोत्पादोद्योग सम्मेलने सहभागं करिष्यति। एतदतिरिच्य गृहमन्त्री तत्र जनपद विकास समन्वय समीक्षण समितेः उपवेशने अपि उपस्थास्यति। तत्रैव गान्धीनगरस्य नागर चिकित्सालये निःशुल्क भोजनाभियानस्य समारम्भम् अपि असौ करिष्यति। सममेव सः वडोदरास्थले महाराज सयाजीराव विश्वविद्यालयस्य दीक्षान्त समारोहे सम्मिलितः अपि भविष्यति। ततः पूर्वं नारदीपुरे सरोवरोद्घाटनं विधाय अनेकेषां विभिन्न विकासकार्याणां शिलान्यासम् अपि गृहमन्त्री करिष्यति। राष्ट्रीय स्वयंसेवक संघ प्रमुखः मोहन भागवतः रक्तदुर्गस्य परिसरे आयोजिते कार्यक्रमे हिंदी उर्दू भाषायां सामवेदस्य अनूदितपुस्तकं विमोचितवान्। सामवेदस्य एषः अनुवादः प्रसिद्धेन चलच्चित्रनिर्मात्रा तन्निर्देशकेन लेखकेन च डॉक्टर इकबाल दुर्रानी इत्येतेन कृतः अस्ति। एतस्य अनूदितपुस्तकस्य विमोचनस्य अवसरे राष्ट्रीय स्वयंसेवक संघस्य राष्ट्रीय कार्यकारी सदस्यः इन्द्रेशकुमारः अवदत् यत् भारतस्य सनातन संस्कृतेः न केनचित् सह द्वन्द्वलेशः अपि अस्ति, यतः संस्कृतिः एषा वसुधैव कुटुम्बकम् इत्येवं भावम् अनुसृत्य सार्वकालिकाय जागतिक कल्याणाय समीहते। सनातन से विरोध नहीं करिए, सनातन के गहरे रहस्य को जानिए। यह सबको जोड़ने वाला है, यह तोड़ने वाला, लड़वाने वाला, बांटने वाला ना था, ना है, ना ही होगा। अन्ताराष्ट्रियापराध न्यायालयेन यूक्रेन देशे युद्धापराधम् अवलम्ब्य रूस राष्ट्रपतेः व्लादिमीर पुतिन इत्येतस्य विरोधे निगडनादेशः प्रकाशितः अस्ति। एषः निगडनादेशः यूक्रेन देशे युद्धापराधाय उत्तरदायित्वारोपमुद्दिश्य प्रकाशितः अस्ति। न्यायालयस्य एतं निर्णयं विरुध्य तावत् रूस देशेन आपत्तिः प्रकटिता। संयुक्त राज्य अमेरिकायाः पूर्व राष्ट्रपतिः डोनाल्ड ट्रम्प इत्येषः प्रतिबन्धापसारणानन्तरं फेसबुक इत्यस्य पुनरेकवारं प्रयोगं प्रारब्धवान्। तदनु तेन शुक्रवासरे प्रथमं तावत् फेसबुक इत्यत्र स्वीय वक्तव्ये प्रकाशितम् अस्ति आई एम बैक इति। अवधेयास्पदम् एतत् यत् द्विवर्षपूर्वं कैपिटल हिल हिंसा प्रकरणे निरर्गल वक्तव्यप्रकाशनानन्तरं मेटा इत्येतेन डोनाल्ड ट्रम्प इत्येतस्य लेखा निलम्बिता आसीत्। भारतेन ऑस्ट्रेलिया देशं विरुध्य क्रीड्यमानायाः एकदिवसीय श्रृंखलायाः प्रथमे संघट्टे ह्यः ऑस्ट्रेलिया दलं 5 स्तोभरक्षा पुरस्सरं पराजितम्। मुम्बईस्थ वानखेड़े क्रीडाङ्गणे ऑस्ट्रेलिया दलेन भारत समक्षं विजयाय 89 धावनाङ्काः उपस्थापिताः आसन्, यान् भारतेन 5 क्रीडकहानिपूर्वकम् एव तावत् विजयलक्ष्यत्वेन अवाप्तम्। स्पर्धा पुरुषः रवीन्द्र जडेजाः चितः जातः। साम्प्रतं प्रमुखाः वार्ताः प्रस्तूयन्ते। प्रधानमंत्री नरेंद्र मोदी अद्य नवदिल्लीस्थे भारतीय कृषि अनुसंधान संस्थाने ग्लोबल मिलेट्स अर्थात् श्री अन्न इत्येतत् आधृत्य आयोज्यमानस्य सम्मेलनस्य उद्घाटनं करिष्यति। प्रधानमंत्री एतस्मिन् अवसरे सम्मेलनम् एतत् सम्बोधयिष्यति अपि। अत्र वैश्विक सम्मेलने शताधिकदेशानां प्रतिनिधयः सम्मिलिताः भविष्यन्ति। प्रधानमंत्री मोदी बांग्लादेशस्य प्रधानमंत्री समासीना च शेख हसीना अद्य भारत बांग्लादेश मैत्री वातीन्धन नालिका रेखायाः उद्घाटनं दृश्यश्रव्यतन्त्रीय समुपवेशनक्रमेण करिष्यतः। एषा भारत बांग्लादेश मैत्री वातीन्धन नालिका रेखा 77,300 कोटि रूप्यकाणां व्ययेन अस्ति निर्मिता। भारतस्य G20 इत्यत्र अध्यक्षतायाः अन्तर्गतस्य नवसङ्घटितस्य स्टार्टअप 20 एंगेजमेंट ग्रुप इत्येतस्य समूहस्य द्वितीया मन्त्रणा अद्य प्रभृति सिक्किमस्य राजधान्यां गंगटोक नगर्याम् आरभते। द्विदिनात्मके अत्र उपवेशने G20 सदस्याः आमन्त्रितदेशानां प्रतिनिधयः स्युः अत्र सम्मिलिताः। केन्द्रीय गृह सहकारिता मंत्री अमित शाह अद्य गुजरातं गमिष्यति। द्विदिनात्मके स्वीये यात्रावधौ गृहमंत्री अद्य भारतीय दुग्धोत्पाद संघ पक्षतः गांधीनगरे आयोज्यमाने 49 दुग्धोत्पादोद्योग सम्मेलने सहभागं करिष्यति। वडोदरा नगरे महाराज सयाजीराव विश्वविद्यालयस्य दीक्षान्त समारोहे अपि असौ सम्मिलितः स्यात्।
अन्ताराष्ट्रियापराधन्यायालयेन यूक्रेन देशे युद्धापराधम् अवलम्ब्य रूस राष्ट्रपतेः व्लादिमीर् पुतिन् इत्येतस्य विरोधे निगडनादेशः प्रकाशितः अस्ति। एषः निगडनादेशः यूक्रेन देशे युद्धापराधाय उत्तरदायित्वारोपमुद्दिश्य प्रकाशितः। संयुक्त राज्य अमेरिकायाः पूर्वराष्ट्रपतिः डोनाल्ड ट्रम्प इत्येषः प्रतिबन्धापसारणानन्तरं फेसबुक इत्यस्य पुनरेकवारं प्रयोगं प्रारब्धवान्। द्विवर्षपूर्वं कैपिटल हिल हिंसा प्रकरणे निरर्गल वक्तव्य प्रकाशनानन्तरं मेटा इत्येतेन डोनाल्ड ट्रम्प इत्येतस्य लेखा निलम्बिता आसीत्। अथ भारतेन ऑस्ट्रेलिया देशं विरुध्य क्रीड्यमानायाः एकदिवसीय श्रृंखलायाः प्रथमे संघट्टे ह्यः ऑस्ट्रेलिया दलं 5 स्तोभरक्षापुरस्सरं पराजितं। स्पर्धापुरुषः तावत् रवीन्द्र जडेजाः चितः जातः। प्रियदर्शकाः, अद्य सायं 6:30 भवन्तः वार्तावल्याः नवीनतमम् अङ्कं निभालयितुं शक्नुवन्ति। अथ यथा पूर्वं श्वः रविवासरीये प्रातः 7:30 एतस्य अङ्कस्य पुनः प्रसारणं द्रष्टुं शक्यते। तस्य शोभते सर्वे जनाः कथयन्ति संस्कृत इस् डेड् लैङ्ग्वेज् मृतभाषा इति। तेन मनसि महान् कोपः भवति। केवलं कोपेन किं प्रयोजनम्? अस्माभिः कार्यं कृत्वा दर्शनीयमस्ति। संस्कृतं जीवद्भाषा अस्ति। अतः जीवद्भाषारूपेण संस्कृतम् आनेतुम् अस्माकम् एषः सङ्कल्पः लोकभाषा हि संस्कृतमिति। एतदृश्यं नूनं मनोमोहकम्। अथ संस्कृतस्य कृते, संस्कृतेः कृते, धर्मस्य च कृते नूनं विशेषास्पदत्वं भजते। मुरगोरा अंग लेले, मुहे शाम रंग लेले, छुप जाऊंगी रात ही में, मुहे प्रिय का संग लेले। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।